Titiyaskandha Ataikadashodhyayah 11th chapter from Sloka 16. Vidura Uvacha Pitrideva Manusyanam Ayuh Paramidam Smritam Paresham Gativachakshva Esyukkalpad Bahilvidaha Bhagavan Vedakalasya Gatim Bhagavato Nanu Bhagavan Vedakalasya Gatim Bhagavato Nanu Bhagavan Vedakalasya Gatim Bhagavato Nanu Vishvam Vichakshate Dhira Yogaradhena Chakshusha Vishvam Vichakshate Dhira Yogaradhena Chakshusha Vishvam Vichakshate Dhira Yogaradhena Chakshusha Bhagavan Vedakalasya Gatim Bhagavato Nanu Vishvam Vichakshate Dhira Maitreya Uvacha Kritam Treta Dvaparancha Kalicheti Chaturyugam Divyai Dvadashabhilvarshaihi Savadhanam Nirupitam Chatvari Trini Dve Chaikam Kritadishu Yatha Kramam Chatvari Trini Dve Chaikam Kritadishu Yatha Kramam Chatvari Trini Dve Chaikam Kritadishu Yatha Kramam Sankhyatāni Sahasrāni Dvigunāni Shatāni Ca Sankhyatāni Sahasrāni Dvigunāni Shatāni Ca Sankhyatāni Sahasrāni Dvigunāni Shatāni Ca Chatvari Trini Dve Chaikam Kritādishu Yatha Kramam Sankhyatāni Sahasrāni Dvigunāni Shatāni Ca Sandhyam Shayorantharena Yakkalashata Sankhyayoho Sandhyam Shayorantharena Yakkalashata Sankhyayoho Sandhyam Shayorantharena Yakkalashata Sankhyayoho Tamevahuryugam Tagnya Yatra Dharmo Vidhiyate Yatra Dharmo Vidhiyate Tamevahuryugam Tagnya Yatra Dharmo Vidhiyate Sankhyaam Shayorantharena
धर्मः चतुष्पान् मनुजान् कृते समनुवर्तते स एवेन्येष्वधर्मेण येति पादेन वर्धत त्रैलोक्यायुगसाहस्रम् बहिरा ब्रह्मणो दिनम् तावत्येव निशातात् यन्निमीलति विश्वसृक् निशावसान आरब्धः लोककल्पोऽनुवर्तते यावद्दिनं भगवतः मनून् भुञ्जन् चतुर्दश स्वं स्वं कालं मनुर्भुङ्क्ते साधिकां हि एकसप्ततिम् मन्वन्तरेषु मनवः तद्वंश्या ऋषयः सुराः भवन्ति चैव युगपत् सुरेशाश्चानुगे च तान् एष दैनन्दिनः सर्गः ब्राह्मस्त्रैलोक्यवर्तनः तिर्यन् पितृदेवानां सम्भवो यत्र कर्मभिः
मन्वन्तरेषु भगवान् बिभ्रत्सत्त्वं स्वमूर्तिभिः मन्वादिभिरिदं विश्वम् अवत्युदित पौरुषः तमो मात्रामुपादाय प्रतिसंवृद्ध विक्रमः कालेनानुगत शेष आस्ते तूष्णीन्दिनात्यये तमेवान्वपि दीयन्ते लोका भूरादयस्त्रयः निशायाम् अनुवृत्तायाम् निर्मुक्त शशिभास्करम् त्रिलोक्यां दह्यमानायां शक्त्या संकर्षणाग्निना यांत्युष्पणा महल्लोकान् जनं भृग्वादयोर्दिताः त्रिभुवनं सद्यः कल्पान्तैदिति सिन्धवः प्लावयन्त्युत्कटाटोप चण्डवातेरितोर्मयः अन्तस्स तस्मिन् सलिल आस्तेऽनन्तासनो हरिः
योगनिद्रा निमीलाक्षः स्तूयमानो जनालयैः एवं विदैरहोरात्रैः कालगत्योपलक्षितैः अपक्षितमिवास्यापि परमायुर्वयः शतम् यद् अधर्मायुषस्तस्य परार्धम् अभिधीयते यद् अर्धमायुषस्तस्य परार्धम् अभिधीयते पूर्वः परार्धोपक्रान्तः अपरोद्यः प्रवर्तते पूर्वस्यादौ परार्धस्य ब्राह्मो नाम महानभूत कल्पो यत्र भवद्ब्रह्मा शब्द ब्रह्मेति यं विदुः तस्यैव चान्ते कल्पो भूत् यं पाद्मम् अभिचक्षते यद्धरेर्नाभिसरस आसील्लोकसरोरुहम् अयं तु कथितः कल्पः द्वितीयस्यापि भारत
इति विख्यातः यत्रासीत् सुकरो हरिः। कालोऽयं विपरार्धाख्यः निमेष उपचर्यते। अव्याकृतस्यानन्तस्य अनादेर्जगदात्मनः कालोऽयं परमान्वादिः विपरार्धान्त ईश्वरः। नैवेशितुं प्रभुर्भूम्न ईश्वरो धाममानिनाम्। विकारैः सहितो युक्तैः विशेषादिभिरावृतः। आण्डकोशो बहिरयं 50 कोटिविस्तृतः। दशोत्तराधिकैर्यत्र प्रविष्टः परमाणुवत्। लक्ष्यतेऽन्तर्गताश्चान्ये कोटिशो ह्यण्डराशयः। तदाहुरक्षरं ब्रह्म सर्वकारणकारणम्। विष्णोर्धाम परं साक्षात् पुरुषस्य महात्मनः।